श्रीललिता मूलमन्त्रकवचम्। अस्य श्रीललिता कवचस्तवरत्नमन्त्रस्य आनन्दभैरवऋषिः अमृतविराट् छन्दः श्रीमहात्रिपुरसुन्दरी ललिता पराम्बा देवता। ऐं बीजं ह्रीं शक्तिः श्रीं कीलकं मम श्रीललिताम्बा प्रसादसिद्ध्यर्थे श्रीललिता कवचस्तवरत्नमन्त्रजपे विनियोगः। ऐं अङ्गुष्ठाभ्यां नमः, ह्रीं तर्जनीभ्यां नमः, श्रीं मध्यमाभ्यां नमः, श्रीं अनामिकाभ्यां नमः, श्रीं कनिष्ठाभ्यां नमः। ऐं करतलकरपुष्टाभ्यां नमः। ऐं हृदयाय नमः। श्रीं शिरसे स्वाहा। श्रीं शिखायै वषट्। श्रीं कवचाय हुं। ह्रीं नेत्रत्रयाय वषट्। ऐं हस्त्राय फट्। भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानं श्रीविद्यां परिपूर्णमेरुशिखरे बिन्दुत्रिकोणे स्थितां वागीशादिसमस्तभूतजननीं मञ्चे शिवाकारके कामाक्षीं करुणारसार्णवमयीं कामेश्वरां कस्थिताम् कान्तां चिन्मयकामकोटिनिलयां श्रीब्रह्मविद्यां भजे। पञ्चपूजां कृत्वा योनिमुद्रां प्रदर्श्य ककारः पातु शीर्षं मे येकारः पातु फालकम् ईकारश्चक्षुषी पातु स्तोत्रे रक्षेल्लकारकः ह्रींकारः पातु नासाग्रं वक्त्रं वाग्भवसंज्ञिकः हकारः पातु कण्ठं मे सकारः स्कन्ददेशकम् ककारो हृदयं पातु हकारो जठरं तथा लकारो नाभिदेशन्तु ह्रीङ्कारः पातु गुह्यकम् कामकूटः सदा पातु कटिदेशं ममावतु सकारः पातु चोरू मे ककारः पातु जानुनी लकारः पातु झङ्गे मे ह्रीङ्कारः पातु गुल्फकौ शक्तिकूटं सदा पातु पादौ रक्षतु सर्वदा मूलमन्त्रकृतं चैतत्कवचं यो जपेन्नरः प्रत्यहं नियतः प्रातस्तस्य लोकावसंवदाः।